श्रीषोडसायुधस्तोत्रं स्वसङ्कल्पकलाकल्पैरायुधैरायुधेश्वरः जुष्टषोडसभीदिव्यैर्जुषतां वः परः पुमान् यदायत्तं जगच्छक्रं कालचक्रं च शास्वतं पातु वस्तत्परं चक्रं चक्ररूपस्य चक्रिनः यत्प्रसूति सतैरासन्द्रुमः परशुलाञ्छिताः स दिव्यो हेतिराजस्या परशुः हेलया हेतिराजेन यस्मिन् दैत्या समुद्रुते शकुन्ता इव शकुन्तः पालयेतवः दैत्यदानवमुख्यानां दण्ड्यानां येन दण्डनं हेतिदण्डे स दण्डोऽसौ भवतां दण्डयेत्विषः अनन्यान्वयभक्तानां रुन्धन्नासामतङ्गजान् अनं कुशविहारो वः पातु हेतिस्वरां कुशः सम्भूय शलभायं ते यत्र पापानि देहिनां स पातु शतवक्त्राग्निहेतिर्हेति स्वरसवः अविद्यां स्वप्रकाशेनाविद्यारूपश्चिनन्ति यः स सुदर्शननिस्त्रिं सौ तु वस्तत्वदर्शनम् क्रियाशक्तिगुणो विष्णोर्यो भवत्यतिशक्तिमान् अकुण्ठशक्ति सा शक्तिरशक्तिं वारयितवः तारत्वं यस्य संस्थाने सप्ते च परिदृश्यते प्रभोः परहरणेन्द्रस्यापाञ्च जन्यः स यं सात्विकमहङ्कारम् आमनन्त्यक्षसायकम् अव्याद्वाक्षक्ररूप स्यात्तनुः सङ्गधन्वनः आयुधेन्द्रेण येनैवा विश्वसर्गो विरच्यते स पासविमोचनम् विहारो येन देवस्य विश्वक्षेत्रकृषिवलः व्यज्यते तेन शिरेणानासि नानासीर वः आयुधानामहं वज्रम् इत्यगीयतयः स स्ति सम्भवः विश्वसंहृतिशक्तिर्या विसृता बुद्धिरूपिणी सावसौदर्शनी भूयाद्गदप्रश्रमणि गदा ौसलेना सु विद्यता मोहमौसलम् शूलिदृष्टमनोर्वाच्यो येन शूलयति द्विषः भवतां तेन भवता त्रिशूलेन विशूलता अस्त्रग्रामस्य कृष्णस्य प्रसूतिं यं प्रचक्षते सोव्यासुदर्शनो विश्वम् आयुधषोडसायुधः श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सतां कृतेयमायुधेन्द्रस्य षोडसायुधसंस्तुतिः इति श्रीवेदान्तदेशिकविरचितं षोडसायुधस्तोत्रं सम्पूर्णम्